हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ श्री कामासिकाष्टकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादधिवसञ्जीयात् कश्चिदद्भुतकेसरी। तपनेन्द्वग्निनयनस्तापानपचिनोतु नः तापनीयरहस्यानां सारः कामासिका। हरिः आकण्ठमादिपुरुषं कण्ठीरवमुपरि कुण्ठितारात् वेगोपकण्ठसङ्गात् विमुक्तवैकुण्ठ बहुमतिमुपासे। बन्धुमखिलस्य जन्तोः बन्धुरपर्यङ्कबन्धरमणीयं विषमविलोचनमीडे वेगवति पुलिनकेलिनरसिंहं। स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः। पर्यङ्कस्थिरधारणाप्रकटित प्रत्यङ्मुखावस्थितिः। प्रायेण प्रणिपेदुष प्रभुरसौ योगं निजं शिक्षयन् कामानातनुतादशेषजगतां कामासिका केसरी। विकस्वरनखस्वरुक्षतहिरण्यवक्षस्थली निरर्गळविनिर्गळत् रुधिरसिन्धु सन्ध्यायिताः। अवन्तु मदनासिका मनुजपञ्च वक्त्रस्य माम् अहं प्रथमिकामिथः प्रकटिताः वा बाहवः। सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्क्रुधि परिस्फुटत् भ्रुकुटिकेऽपि वक्त्रे कृते। कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशादृशा व्यतिभिषज्यते व्यज्यते। त्वयि रक्षति रक्षकैः किमन्यैस्त्वयि चारक्षति रक्षकैः किमन्यैः। इति निश्चितधीश्रयामि नित्यं नृहरे वेगवति तटाश्रयं त्वाम्। इत्थं स्तुतः सकृदिहाष्टभिरेशपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः। दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामासिका नरहरिर्वितनोतु कामान्। इति श्रीकामासिकाष्टकं सम्पूर्णम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।